ശ്രീ ശ്രീഗുരുവായം ദശകം രണ്ട് ഭഗവത് സ്വരൂപമാധുര്യവും ഭക്തിമഹത്വവും കാരുണ്യകുലനേത്രമാദ്രഹസിതോനുടം ഖണ്ഡോദ്യന്മകരാഭകുണ്ടുഗം कण्ठोज्ज्वलत् कौस्तुभं त्वद्रूपं वनमाल्यहारपडलश्रीवत्सदिप्रंभजे केयूराङ्गदकङ्गणोत्तममकारत्नाङ्गुलीयाङ्गिद श्रीमद्बाहुचतुष्कसङ्गद गदा शङ्घारि काञ्चित् काचन काञ्जिलाञ्जिदलसत् पीताम्बरालम्बिनी आलम्बेविमलाम्बुजर्युतिपदाम् मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽ सम्मोहनं मोहनात् कान्दं कादिनिधानि मधुरम् माधुर्यधुर्यादवी सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुदुगं पुष्णादिविष्णो विभो तत्तादृङ्मधुरात्मकं तव बभुवो सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्यादकष्टमच्युतविभो त्वद्रूपमानोज्ञगप्रेमस्थैर्यमयाद चापल चापलबलात् चापल्यवार्तोऽदभूत् लक्ष्मीस्तावकरामणीयकहृदैवेयम् वेयं स्थिरेदि अस्मिन्नन्यदपि प्रमाणमधुना पठ्यामि लक्ष्मीपदे ये त्वध्यानगुणानुकीर्तनरसा सक्ता हि भक्ता जनाः तेष्वेषा वसदि स्थिरैव दैदप्रस्तावदत्तादरा एवम्भूतमनोज्ञता नवसुधा निष्यन्दसन्दोहनम् त्वद्रूपं परचिद्रसायनमयं चेदोहरं शृण्वदाम् सद्य प्रेरयते मदयदे रोमाञ्चयत्यङ्गगं व्यासिञ्चत्यभिशीदबाष्पविसरैः आनन्दमूर्च्छोद्भवैः एवम्भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयान्धृशोत्तमधरो योगीश्वरेयते सौन्दर्यैकरसात्मके तुयि खलु प्रेमप्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैः लभ्या रमावल्लभा निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभिधम् तद्दूरेऽद्य फलं यदौपनिषदज्ञानो बलेभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमदरं चित्तस्य तस्मात् विभो त्वत्प्रेमात्मगभक्तिरेव स्वादीयसी श्रेयसी अत्यायासकराणि आचर्य आचर्यनिर्यन्मलाः बोधे भक्तिपथेथवाप्युचि ददाम् आयान्ति किं तावता क्लिष्ट्वा तर्कपथे परं तव वपुः ब्रह्माख्यमन्ये पुनः चित्ताद्र त्वमृदे विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मादरैः त्वद्भक्तिस्तु कथारसामृदझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवी अक्लेशतस्तन्वरी सद्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पद प्रेम प्रौढिरसाद्रदा द्रुतधरम्